ओम श्री परमात्मने नमः। श्रीमद्भागवतमाहात्म्यम् अथ चतुर्थोऽध्यायः। सूत उवाच। अथ वैष्णवचित्तेषु दृष्ट्वा भक्तिमलौकिकीं निजलोकं परित्यज्य भगवान् भक्तवत्सलः वनमाली घनश्यामः पीतवासा मनोहरः काञ्चीकलापरुचिरोल्लसन्मुकुटकुण्डलः त्रिमङ्गलललितो ललितश्चारुकौस्तुभेन विराजितः कोटिमन्मथलावण्यो हरिचन्दनचर्चितः परमानन्दचिन्मूर्तिर्मधुरो मुरलीधरः आविवेश स्वभक्तानां हृदयान्यमलानि च वैकुण्ठवासिनो ये च वैष्णवा उद्धवादयः तत्कथाश्रवणार्थे ते गूढरूपेण संस्थिताः। तदा जय जयारावौ रसपुष्टिरलौकिकी चूर्णप्रसूनवृष्टिश्च मुहुः शङ्करवोऽप्यभूत् तत्सभासंस्थितानां च देहगेहात्मविस्मृतिः दृष्ट्वा च तन्मयावस्थां नारदो वाक्यमब्रवीत् अलौकिकोऽयं महिमा मुनीश्वराः सप्ताहजन्योऽद्य विलोकितो मया मूढाः शठा ये पशुपक्षिणोऽत्र सर्वेऽपि निष्पापतमा भवन्ति। अतो नृलोकेननु नास्ति किञ्चित् चित्तस्य शोधाय कलौ पवित्रम् अघौघविध्वंसकरं तथैव कथासमानं भुवि नास्ति चान्यत् के विशुध्यन्ति वदन्तु मह्यं सप्ताहयज्ञेन कथामयेन कृपालुभिर्लोकहितं विचार्य प्रकाशितः कोऽपि नवीनमार्गः। कुमाराः ऊचुः ये मानवाः पापकृतस्तु सर्वदा सदा दुराचाररता विमर्गगाः क्रोधाग्निदग्धाः कुटिलाश्च कामिनः सप्ताहयज्ञेन कलौ पुनन्ति ते सत्येन हीनः पितृमातृदूषकास्तृष्णाकुलाश्चाश्रमधर्मवर्जिताः ये दम्भिका मत्सरिणोऽपि हिंसकाः सप्ताहयज्ञेन कलौ पुनन्ति ते पञ्चोग्रपापाश्छलछद्मकारिणः क्रूराः पिशाचा इव निर्दयाश्च ये ब्रह्मस्वपुष्टा व्यभिचारकारिणः सप्ताहयज्ञेन कलौ पुनन्ति ते कायेन वाचा मनसापि पातकं नित्यं प्रकुर्वन्ति शठाहटेन ये परस्वपृष्टा मलिना दुराशयाः सप्ताहयज्ञेन कलौ पुनन्ति ते। अत्र ते कीर्तयिष्यामि इतिहासं पुरातनं यस्य श्रवणमात्रेण पापहानिः प्रजायते। तुङ्गभद्रातटे पूर्वमभूत्पत्तनमुत्तमं यत्र वर्णाः स्वधर्मेण सत्यसत्कर्मतत्पराः आत्मदेवः पुरे तस्मिन् सर्ववेदविशारदः श्रौतस्मार्तेषु निष्णातो द्वितीय इव भास्करः भिक्षुको वित्तमान् लोके तत्प्रिया धुन्धुली स्मृता स्ववाक्यस्थापिता नित्यं सुन्दरी सुकुलोद्भवा लोकवार्तारता क्रूरा प्रायशो बहुजल्पिका शूरा च गृहकृत्येषु कृपणा कलहप्रिया एवं निवसतोः प्रेम्णा दम्पत्यो रममाणयोः अर्थाः कामास्तयोरासन्नसुखाय गृहादिकम् पश्चाद्धर्मः समारब्धास्ताभ्यां सन्तानहेतवे गोभूहिरण्यवासांसि दैनेभ्यो यच्छतः सदा धनार्थे धर्ममार्गेण ताभ्यां नीतः तथापि च न पुत्रो नापि वा पुत्री ततश्चिन्तातुरो भृशम् एकदा सद्वजः दुःखात् गृहं त्यक्त्वा वनं गतः मध्याह्ने त्रिषुतो जातस्तडागं समुपेयवान् पीत्वा जलं निषण्णस्तु प्रजा दुःखेन कर्षितः मुहूर्तादपि तत्रैव सन्न्यासी कश्चिदागतः दृष्ट्वा पीतजलं तं तु विप्रो यातस्तदन्तिकं नत्वा च पादयोस्तस्य निःश्वसन् संस्थितः पुरः यतुरुवाच कथं रोदषि विप्रत्वं का ते चिन्ता बलीयसी वदत्वं सत्वरं बह्यं स्वस्य दुःखस्य कारणं। ब्राह्मण उवाच किं ब्रमीमिषे दुःखं पूर्वपापेन सञ्चितं मदीयाः पूर्वजास्तोऽयं कवोष्णमुपभुञ्जते यद्दत्तं नैव गृह्णन्ति प्रीत्या देवादुजातयः प्रजादुःखेन शून्योऽहं प्राणास्त्यक्तुमिहागतः धिग्जीवितं प्रजाहीनं धिग्गृहं च प्रजां विना
धिग्धनं चानपत्यस्य धिक्पुलं सन्ततिं विना पाल्यते या मया धेनुः सा वन्ध्या सर्वथा भवेत् यो मया रोपितो वृक्षः सोऽपि वन्ध्यस्त्वमाश्रयेत् यत्फलं मद्गृहायातं तच्च शीघ्रं विनश्यति निर्भाग्यस्यानपत्यस्य किमतो जीवितेन मे इत्युक्त्वा सरुरोदोच्चैस्तत्पार्श्वे दुःखपीडितः तदा तस्य यतेश्चित्ते करुणाभूद्गरीयसी तद्भालाक्षरमालां च वाचयामास योगमान् सर्वे ज्ञात्वा यतिः पश्चात् विप्रमुचे सविस्तरं यतुर्वाच मुञ्चा ज्ञानं प्रजारूपं बलिष्ठा कर्मणो गतिः विवेकं तु समासाद्य त्यज संसारवासनां शृणु विप्रमया तेद्या प्रारब्धं च विलोकितं सप्तजन्मावधितव पुत्रो नैव च सन्तते सगरो दुःखमवापाङ्गः पुराय तथा रे मुञ्चाद्य कुटुम्बाशां सन्न्यासे सर्वथा सुखं ब्राह्मण उवाच विवेकेन भवेत् किं मे पुत्रं देहि बलादपि नो चेत् त्यजाम्यहं प्राणास्त्वदग्रे शोकमूर्छितः पुत्रादिसुखहीनोऽयं सन्न्यासः शुष्क एव हि गृहस्थः सरसो लोके पुत्रपौत्रसमन्वितः इति विप्राग्रहं दृष्ट्वा प्राब्रवीत् स तपोधनः चित्रकेतुर्गतः कष्टं विधिलेखविमार्जनात् न यास्यसि सुखं पुत्राद्यथा दैव हतोद्यमः अतो हठेन युक्तोऽसि ह्यर्थिनं किं वदाम्यहं तस्याग्रहं विसमालोक्य फलमेकं च दत्तवान् इदं भक्षय पत्न्या त्वं ततः पुत्रो भविष्यति सत्यं शौचं दयादानामेकभक्तं तु भोजनं वर्षावधि स्त्रिया कार्ये तेन पुत्रोऽति निर्मलः एवमुक्त्वा ययो योगे विप्रस्तो गृहमागतः पत्न्याः पाणौ फलं दत्त्वा स्वयं यातस्तु कुत्रचित् तरुणी कुटिला तस्या सख्यग्रे चरुरोधः अहो चिन्ता ममोत्पन्ना फलं चाहं न भक्षये फलभक्षेण गर्भः स्यात् गर्भेणोदरवृद्धिदा स्वल्पभक्षं ततो शक्तिर्गृहकार्ये कथं भवेत् दैवाद्घाटी व्रजेत् ग्रामे पालयेत् गर्भिणी कथं शुष्कवन्निवसेद्गर्भस्थं कुक्षेः कथमुत्सृजेत् तिर्यक्चेदागतो गर्भस्तदा मे मरणं भवेत् प्रसूतौ दारुणं दुःखं सुकुमारी कथं सहे मन्दायां मयि सर्वस्वं ननान्दा संहरेत्तदा सत्यशौचादिनियमो दुराराध्यः स दृश्यते लालने पालने दुःखं प्रसूतायाश्च वर्तते वन्ध्या वा विधवा नारी सुखिनी चेति मे मतिः एवं कुतर्कयोगेन तत्फलं नैव भक्षितं पत्न्या पृष्ठं फलं भुक्तं चेति तैरितम् एकदा भगिनी तस्यात् तद्गृहं स्वेच्छया आगता तदग्रे कथितं सर्वे चिन्तयं महती हि मे दुर्बला तेन दुःखेन ह्यनुजे करवाणि किं साब्रवीन्मम गर्भोऽस्ति तं दास्यामि प्रसूतितः तावत्कालं सगर्भे वा गुप्ता तिष्ठगृहे सुखं वित्तं तं मत्पतेर्यच्छा सते दास्यति बालकं षाण्मासिको मृतो बाला इति लोके वदिष्यति तं बालं पोषयिष्यामि नित्यमागत्य ते गृहे फलमर्पयधेन्वै त्वं परीक्षार्थे तु साम्प्रतं तदा चरितं सर्वं तथैव स्त्रीस्वभावतः अथ कालेन सा नारी प्रसूता बालकं तदा आनीय जनको बालं रहस्ये धुन्धुलीं ददौ तया च कथितं भर्त्रे प्रसूतः सुखमर्भकः लोकस्य सुखमुत्पन्नामात्मदेव प्रचोदयात् ददौ दानं द्विजातिभ्यो जातकर्म विधाय च गीतवादित्रघोषो भूत्तद्वारे मङ्गलं बहु भर्तुरग्रे विविधवाक्यं स्तन्यं नास्ति कुचे मम अन्यस्तन्येन निर्दुग्धा कथं पुष्णामि बालकं मत्स्वसुश्च प्रसूताया मृतो बालस्तु वर्तते तामा कार्यगृहे रक्षा सा तेर्भं पोषयिष्यति पतिना तत्कृतं सर्वे पुत्ररक्षणहेतवे पुत्रस्य धुन्धुकारीति नाम मात्रा प्रतिष्ठितं त्रिमासे निर्गते चाथ साधेनुः सुषुवेर्भकं सर्वाङ्गसुन्दरं दिव्यं निर्मलं कनकप्रभं दृष्ट्वा प्रसन्नो विप्रस्तु संस्कारान् स्वयमाददे
स्वयमादधे मत्वाश्चर्यं जनाः सर्वे दिदृक्षार्थं समागताः। भाग्योदयोऽधुना जाता आत्मदेवस्य पश्यता धेन्वा बालः प्रसूतस्तु देवरूपीति कौतुकं न ज्ञातं तद्रहस्यं तु केनापि विधियो गतः। गोकर्णं तं सुतं दृष्ट्वा गोकर्ण नाम चाकरोत् कियत्कालेन तो जातो तरुणो तनया उभौ। गोकर्णः पंडितो ज्ञानी धुन्धुकारी महाखलः स्नानशौचक्रियाहीनो दुर्भक्षी क्रोधवर्धितः दुष्परिग्रहकर्ता च शवहस्तेन भोजनं चौरः सर्वजनद्वेषी परमेष्मप्रदीपकः लालनायार्भकान् धृत्वा सद्यः कोपे न्यपातयत् हिंसकः शस्त्रधारी च दीनान्धानां प्रपीडकः चाण्डालाभिरतो नित्यं पाशहस्ताश्वसङ्गतः तेन वैश्याकुसङ्गेन पितरं वित्तं तु नाशितम् एकदा पितरौ ताड्यापात्राणि स्वयमाहरत् तत्पिता कृपणः प्रोच्चैर्धनहीनो रुरोधः वन्ध्यत्वं तु समीचीनं कुपुत्रो दुःखदायकः क्व तिष्ठामि क्व गच्छामि को मे दुःखं विपोहयत् प्राणास्त्यजामि दुःखेन हा कष्टं मम संस्थितं तदानीं तु समागत्य गोकर्णो ज्ञानसंयुतः बोधयामास जनकं वैराग्यं परिदर्शयन् असारः खलु संसारो दुःखरूपी विमोहकः सुतः कस्य धनं कस्य स्नेहवान् ज्वलते निशं न चेन्द्रस्य सुखं किञ्चिन्न सुखं चक्रवर्तिनः सुखमस्ति विरक्तस्य मुनेरेकान्तजीविनः मुञ्चाज्ञानं प्रजारूपं मोहतो नरके गतिः निपतिष्ठति देहोऽयं सर्वं त्यक्त्वा वनं व्रजा तद्वाक्यं तु समाकर्ण्य गन्तुकामः पिता ब्रवीत् किं कर्तव्यं मुने तात तत्त्वं वद सविस्तरम् अन्धूकूपे स्नेहपाशे बद्धा पङ्गुरहं शठा कर्मणा पतितो नूनं मामुद्धर दयानिधे गोकर्ण उवाच देहे स्थिमान् सुरिधुरेऽभिमतिं त्यजत्वं जाया सुतादिषु सदा ममतां मुमुञ्च पश्यानिशं जगदिदं क्षणभङ्गनिष्ठं वैराग्यरागरसिको भवभक्तिनिष्ठः धर्मे भजस्व सततं त्यज लोकधर्मान् सेवस्व साधुपुरुषान् जहि कामतृष्णाम् अन्यस्य दोषगुणचिन्तनमाशु मुक्त्वा सेवाकथारसमहो नितरां पिबत्वम् एवं सुतोक्तवशतोऽपि गृहं विधाय यातो वनं स्थिरमतिर्गतषष्टिवर्षः युक्तो हरेरनुदिनं परिचर्ययासौ श्रीकृष्णमापनियतं दशमस्य पाठात्। श्रीपद्मपुराणे उत्तरखण्डे श्रीमद्भागवत महात्म्ये विप्रमोक्षो नाम चतुर्थोऽध्यायः। श्रीकृष्णार्पणमस्तु।